अथ मोक्षसन्न्यासयोगनामको अष्टादशोऽध्यायः आरभ्यते। अर्जुन उवाच सन्न्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुम् त्यागस्य च ऋषिकेश पृथक् केशिनिषोदनम्। श्रीभगवानुवाच काम्यानां कर्मणां न्यासम् सन्न्यासम् कवयो विदुः सर्वकर्मफलत्यागम् प्राहुस्त्यागम् विचक्षणाः। त्याज्यम् दोषवदित्येके कर्म प्राहुर्मनीषिणः। यज्ञदानतपः कर्म न त्याज्यमिति चापरे निश्चयम् शृणु मे तत्र त्यागे भरतसत्तम। त्यागो हि पुरुषव्याघ्र त्रिविधः सम्प्रकीर्तितः। यज्ञदानतपः कर्म न त्याज्यम् कार्यमेव तत्। यज्ञो दानम् तपश्चैव पावनानि मनीषिणाम्। एतान्यपि तु कर्माणि सङ्गम् त्यक्त्वा फलानि च कर्तव्यानेति मे पार्थ निश्चितम् मतमुत्तमम्। नियतस्य तु सन्न्यास कर्मणो नोपपद्यते मोहात् तस्य परित्याग तामसः परिकीर्तितः। दुःखमित्येव यत्कर्म कायक्लेशभयात् त्यजेत् स कृत्वा राजसं त्यागम् नैव त्यागफलम् लभेत्। कार्यमित्येव यत्कर्म नियतम् क्रियतेऽर्जुन सङ्गम् त्यक्त्वा फलम् चैव स त्यागः सात्विको मतः। न द्वेष्ट्यः कुशलम् कर्म कुशलेनानुषज्यते त्यागे सत्त्वसमाविष्टो मेधावी छिन्न संशयः। न हि देहभृता शक्यम् त्यक्तुम् कर्मण्यशेषतः। यस्तु कर्म फलत्यागे सत्यागित्यभिधीयते। अनिष्टमिष्टम् मिश्रम् च त्रिविधम् कर्मणः फलम् भवत्यत्यागिनाम् प्रेत्य न तु सन्न्यासिनाम् क्वचित्। पञ्चेतानि महाबाहो कारणानि निबोध मे साङ्ख्ये कृतान्ते प्रोक्तानि सिद्धे सर्वकर्मणाम्। अधिष्ठानम् तथा कर्ता करणम् च पृथग्विधम् विविधाश्च पृथक् चेष्टा दैवम् चैवात्र पञ्चमम्। शरीरवाङ्मनोभिर्यत् कर्म प्रारभते नरः न्याय्यम् वा विपरीतम् वा पञ्चैते तस्य हेतवः। तत्रैवम् सति कर्तारम् मात्मानम् केवलम् तु यः पश्यत्यत्कृतबुद्धित्वान् न स पश्यति दुर्मते। यस्य नाहङ्कृतो भावो बुद्धिर्यस्य न लिप्यते हत्वापि स इमान् लोकान् न हन्ति न निबध्यते। ज्ञानम् ज्ञेयम् परिज्ञाता त्रिविधा कर्म चोदना करणम् कर्म कर्तेते त्रिविधः कर्म सङ्ग्रहः। ज्ञानम् कर्म च कर्ता च त्रिधैव गुणभेदतः प्रोच्यते गुणसङ्ख्याने यथावत् शृणुतान्यपि। सर्वभूतेषु येनैकम् भावमव्ययमीक्षते अविभक्तम् विभक्तेषु तज्ज्ञानम् विद्धि सात्विकम्। पृथक्त्वेन तु यज्ञानम् नानाभावान् पृथग्विधान् वेत्ति सर्वेषु भूतेषु तज्ज्ञानम् विद्धि राजसम्। यत्तु कृष्णवदेकस्मिन् कार्ये सक्तमहेतुकम् अतत्त्वार्थवदल्पम् च तत्तामसमुदाहृतम्। नियतम् सङ्गरहितम् अरागद्वेषतः कृतम् अफलप्रेप्सुना कर्म यत्तत् सात्विकमुच्यते। यत्तु कामेप्सुना कर्म साहङ्कारेण वा पुनः क्रियते बहुलायासम् तद्राजसमुदाहृतम्। अनुबन्धम् क्षयम् हिंसाम् अनवेक्ष्य च पौरुषम् मोहादारभ्यते कर्म यत्तत्तामसमुच्यते। मुक्तसङ्गो न संवादे धृत्युत्साहसमन्वितः सिद्ध्यसिद्ध्योर्निर्विकारः कर्ता सात्विक उच्यते। रागे कर्म फलप्रेप्सु लब्धो हिंसात्मको शुचिः हर्षशोकान्वितः कर्ता राजसः परिकीर्तितः। अयुक्तः प्राकृतः स्तब्धः शठो नैष्कृतिकोल्लसः विषादे दीर्घसूत्रे च
कर्ता तामस उच्यते बुद्धिर्भेदम् धृतिश्चैव गुणतस्त्रिविधम् शृणु प्रोच्यमानमशेषेण पृथकत्वेन धनञ्जय प्रवृत्तिम् च निवृत्तिम् च कार्याकार्ये भयाभये बन्धम् मोक्षम् च या वेत्ते बुद्धिः सा पार्थ सात्विके यया धर्ममधर्मम् च कार्यम् चाकार्यमेव च अयथावत् प्रजानाते बुद्धिः सा पार्थ राजसे अधर्मम् धर्ममिति या मन्यते तमसावृता सर्वार्थान् विपरीतांश्च बुद्धिः सा पार्थ तामसे धृत्या यया धारयते मनः प्राणेन्द्रियक्रिया योगेनाव्यभिचारिण्या धृतिः सा पार्थ सात्विके यया तो धर्मकामान् तान् धृत्या धारयतेऽर्जुन प्रसङ्गेन फलाकाङ्क्षी धृतिः सा पार्थ राजसे यया स्वप्नम् भयम् शोकम् विषादम् मतमेव च न विमुच्यन्ति दुर्मेधा धृतिः सा पार्थ तामसे सुखम् त्विदानीम् त्रिविधम् शृणु मे भरतर्षभ अभ्यासाद्रमते यत्र दुःखान्तम् च निगच्छते यत्तदग्रे विषमिव परिणामे मृतोपमम् तत्सुखम् सात्विकम् प्रोक्तम् आत्मबुद्धिप्रसादजम् विषयेन्द्रियसंयोगात् यत्तदग्रे मृतोपमम् परिणामे विषमिव तत्सुखम् राजसं स्मृतम् यदग्रे चानुबन्धे च सुखम् मोहनमात्मनः निद्रालस्य प्रमादोत्थम् तत्तामसमुदाहृतम् न तदस्ति पृथिव्याम् वा दिवि देवेषु वा पुनः सत्त्वम् प्रकृतिजैर्मुक्तम् यदेभिः स्यात् त्रिभिर्गुणैः ब्राह्मणक्षत्रियविषाम् शूद्राणाम् च परन्तप कर्माणि प्रविभक्तानि स्वभावप्रभवैर्गुणैः शमोदमस्तपः शौचम् क्षान्तिरार्जवमेव च ज्ञानम् विज्ञानमास्तिक्यम् ब्रह्मकर्म स्वभावजम् शौर्यम् तेजो धृतिम् दाक्ष्यम् युद्धे चाप्यपलायनम् दानमीश्वरभावश्च क्षात्रम् कर्म स्वभावजम् कृषिगोरक्षवाणिज्यम् वैश्च कर्म स्वभावजम् परिचर्यात्मकम् कर्म शूद्रस्यापि स्वभावजम् स्वे स्वे कर्मण्यभिरतः संसिद्धिम् लभते नरः स्वकर्म निरतः सिद्धिम् यथा विन्दति तच्छृणु यतः प्रवृत्तिभूतानाम् येन सर्वमिदम् ततम् स्वकर्मणा तमभ्यर्च्य सिद्धिम् विन्दति मानवः श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् स्वभावानियतम् कर्म कुर्वन्नाप्नोति किल्बिषम् सहजम् कर्म कौन्तेय सदोषमपि न त्यजेत् सर्वारम्भा हि दोषेण धूमेनाग्निरिवावृता असक्तबुद्धिः सर्वत्र जितात्मा विगतस्पृहः नैष्कर्म्य सिद्धिम् परमाम् सन्न्यासेनाधिगच्छते सिद्धिम् प्राप्तो यथा ब्रह्म तथाप्नोति निबोध मे समासेनैव कौन्तेय निष्ठा ज्ञानस्य या परा बुद्ध्या विशुद्ध्या युक्तो धृत्यात्मानम् नियम्य च शब्दादीन् विषयान् त्यक्त्वा रागद्वेषोऽभ्युदस्य च विवेक्तस्ते लग्वासे यत वाक्कायमानसः ध्यानयोगपरो नित्यम् वैराग्यम् समुपाश्रितः अहङ्कारबलम् दर्पम् कामम् क्रोधम् परिग्रहम् विमुच्य निर्ममः शान्तो ब्रह्मभूयाय कल्पते ब्रह्मभूतः प्रसन्नात्मा न शोचति न काङ्क्षते समः सर्वेषु भूतेषु मद्भक्तिम् लभते परम् भक्त्या मामभिजानाते यावान्यश्चास्मि तत्त्वतः ततो माम् तत्त्वतो ज्ञात्वा विशते तदनन्तरम् सर्वकर्माण्यपि सदा कुर्वाणो मद्व्यपाश्रयः मत्प्रसादादवाप्नोते शाश्वतम् पदमव्ययम् चेतसा सर्वकर्माणि मयि सन्न्यस्य मत्परः बुद्धियोगमुपाश्रित्य मच्चित्तः सततम् भव मच्चित्तः सर्वदुर्गाणि मत्प्रसादात् तरिष्यसि
अथ चेत्त्वमहङ्कारान् न श्रोष्यसि विनङ्क्ष्यसि यदहङ्कारमाश्रित्य न चोच्य इति मन्यसे मिथ्येष्वव्यवसायस्ते प्रकृतिस्त्वाम् नियुक्ष्यते स्वभावजेन कौन्तेय निबद्धस्वेन कर्मणा कर्तुम् नेच्छसि यन्मोहात् करिष्यस्य वशोऽपि तत् ईश्वरः सर्वभूतानाम् हृद्देशेऽर्जुन तिष्ठते भ्रामयन् सर्वभूतानि यन्त्रारूढानि मायया तमेव शरणम् गच्छ सर्वभावेन भारत तत्प्रसादात् पराम् शान्तिम् स्थानम् प्राप्स्यसि शाश्वतम् इति ते ज्ञानमाख्यातम् गुह्यात् गुह्यत्तरम् मया विमृश्येतद्दशेषेण यथेच्छसि तथा कुरु सर्वगुह्यतमम् भूय शृणु मे परमम् वचः इष्टोऽसि मे दृष्टमिति ततो वक्ष्यामि ते हितम् मन्मना भव मद्भक्तो मद्याजे माम् नमस्कुरु मामे वक्ष्यसि सत्यम् ते प्रतिजाने प्रियोऽसि मे सर्वधर्मान् परित्यज्य मामेकम् शरणम् व्रज अहम् त्वाम् सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः इदम् ते न तपस्काय न भक्ताय कदाचन न चाशुश्रूषवे वाच्यम् न च माम् योऽभ्यसूयते य इमम् परमम् गुह्यम् मद्भक्तिस्त्वभिधास्यते भक्तिम् महि पराम् कृत्वा माम् मे वैश्यत्य संशयः न च तस्मान् मनुष्येषु कश्चिन्मे प्रियकृत्तमः भविता न च मे तस्मात् अन्यः प्रियतरो भुवे अध्येष्यते च य इमम् धर्म्यम् संवादमावयोः ज्ञानयज्ञेन तेनाहम् इष्टस्यामिति मे मतिः श्रद्धावाननुसूयश्च शृणुयादपि यो नरः सोऽपि मुक्तः शुभान् लोकान् प्राप्नुयात् पुण्यकर्मणाम् कच्चिदेतच्छ्रुतम् पार्थ त्वयैकाग्रेण चेतसा कच्चिदज्ञानसम्मोह प्रनष्टस्ते धनञ्जय अर्जुन उवाच नष्टो मोहस्मृतिर्लब्ध्वा त्वत्प्रसादान्मयाच्युत स्थितोऽस्मि गतसन्देहः करिष्ये वचनम् तव सञ्जय उवाच इत्यहम् वासुदेवस्य पार्थस्य च महात्मनः संवादमिममश्रोषम् अद्भुतम् रोमहर्षणम् व्यासप्रसादात् श्रुतवान् एतद्गुह्यमहम् परम् योगम् योगेश्वरात् कृष्णात् साक्षात् कथयतः स्वयम् राजन् संस्मृत्य संवादमिममद्भुतम् केशवार्जुनयो पुण्यम् हृष्यामि च मुहुर्मुहुः तच्च संस्मृत्य रूपमत्यद्भुतम् हरेः विस्मयो मे महान् राजन् हृष्यामि च पुनः पुनः यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवा नेतिर्मतिर्मम ॐ तत्सदिति श्रीमद्भगवत् गीतासूपनिषत्सु ब्रह्मविद्यायाम् योगशास्त्रे श्रीकृष्णार्जुन संवादे मोक्षसन्न्यासयोगो नाम 18 श्रीनारायणार्पणमस्तु हरिः ॐ तत्सत् हरिः ॐ तत्सत् हरिः ॐ तत्सदिति।